भूखण्डं वारणाण्डं परवरविरटं डम्पडम्पोरुडम्पं डिं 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 डिडिम्बं दहमपि दहमैर्झम्पझम्पैश्च झम्पैः तुल्यास्तुल्यास्तु तुल्या धुमधुमधुमकैः कुङ्कुमाङ्कैः कुमाङ्कैः एतत्ते पूर्णयुक्तं महरः करः पातु मां नारसिंहः। भूभृद्भूभृद्भुजङ्गं प्रलयरववरं प्रज्वलज्वालमालं खर्जर्जं खर्जदुर्जं खखच खच खचित् खर्जदुर्जर्जयन्तं भूभागं भोगभागं गगगगगगनं गर्दमत्युग्रगण्डं स्वच्छं पुच्छं स्वगच्छं स्वजनजननुतः पातु मां नारसिंहः। येनाभ्रं गर्जमानं लघु लघुमकरोर्बालचन्द्रार्कदंष्ट्रः हेमां भोजं सरोजं जट जट जटिलो जाड्यमानस्तु भीतिः दन्तानां बाधमानां खगट खगटवो भोजजानुः सुरेन्द्रः निष्प्रत्यूहं स राजा गह गह गहतः पातु मां नारसिंहः। शङ्खं चक्रं च चापं परशुमिषुमसिं शूलपाशाङ्कुशास्त्रं बिभ्रन्तं वज्रखेटं हलमुसलगदा कुन्त्यमत्युग्रदंष्ट्रं ज्वालाकेशं त्रिनेत्रं ज्वलदनलनिभं हारकेयोरभूषं वन्दे प्रत्येकरूपं परपदनिवसः पातु मां नारसिंहः। पादद्वन्द्वं धरित्री कटिविपुलतरो मेरुमध्यूढ्वमूरुं नाभिर्ब्रह्माण्डसिन्धुर्हृदयमपि भवो भूतविद्वत्समेतः दुश्चक्रान्तं स्वबाहुं कुलिशनखमुखं चन्द्रसूर्याग्निनेत्रं वक्त्रं वह्निः सुविद्युत्सुरगणविजयः पातु मां नारसिंहः। नासाग्रं पीनगण्डं परबलमथनं बद्धकेयूरहारं रौद्रं दंष्ट्राकरालम् अमितगुणगणं कोटिसूर्याग्निनेत्रं गाम्भीर्यं पिङ्गलाक्षं भ्रुकुटितविमुखं षोडशार्धार्धबाहुं वन्दे भीमाट्टहासं त्रिभुवनविजयः पातु मां नारसिंहः। केके नृसिंहाष्टके नरवरसदृशं देवभीत्वं गृहीत्वा देवाद्यो विप्रदन्दं प्रतिवचनपयायाम्यनः प्रत्यनैषीः। शापं चापं च खड्गं प्रहसितवदनं चक्रचक्रीचकेन ओमित्ये दैत्यनादं प्रकच विविदुषा पातु मां नारसिंहः। झं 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 झकारं झष झष झषितं जानुदेशं झकारं हुं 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 हुकारं हरितकहसायं दिशे वं वकारं वं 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 वकारं वदनदलिततं वामपक्षं सुपक्षं लं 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 लकारं लघुगुणविजयः पातु मां नारसिंहः। भूतप्रेतपिशाचयक्षगणशो देशान्तरोच्चाटनात् चोरव्याधिमहाज्वरं भयहरं शत्रुक्षयं निश्चयं सन्ध्याकालजपं तमष्टकमिदं सद्भक्तिपूर्वादिभिः प्रह्लादेन वरो वरस्तु जयिता सत्पूजितां भूतये।